नमस्ते प्रिय श्रोतारः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी स्वस्य कर्मणः निष्कासितः कर्मकरः वैराग्यबुद्ध्या पूर्वस्थापनम् अग्निसात् अकरोत्। तृश्शिवपेरूर समाजे नगरपरिधिदेशे मुण्डूर नाम प्रदेशे प्रवर्तमानस्य गल्फ पेट्रोकेमिकल इति तैलसङ्घे अधिक्रम्य अर्धरात्रौ एतत् पैशाचिकं कर्म सः अकरोत्। स्थापनस्य वाहनचालकवृत्तिं कृतस्य अस्य नूतनकर्म कर्तुं विसम्मतं विमुखतां च प्रकटिते सति कर्मणः निष्कासितः आसीत्। अस्मात् विद्वेषात् एव अत्यन्तं नीच कर्म सः अकरोत् इति सः ऋषिपुरुषान् न्यवेदयत्। 3 कोटि रूप्यकाणि विनष्टानि इति प्रबन्धकसङ्घः न्यवेदयत्। अपि भवन्तः प्रतिदिनं बियर् नाम मद्यस्य भोक्तारः सन्ति तर्हि शृण्वन्तु भवन्तः। प्रतिदिनं बियर् मद्यस्य पानम् अतीव गुरुतर आरोग्यप्रश्नानि संवर्धयन्ति इति भिषग्वराः प्रस्तावयन्ति। इतरमद्यादपेक्ष्य बियर् मद्यस्य आल्कोहोल् अंशः न्यूनः इति विजानाति। अधुना आधुनिकपठनात् एतत् असत्यमिति ज्ञायते। बहु कलोरि ऊर्जस्य आधिक्यात् अमित दुर्मेधोवर्धनाय एतत् पानीयं पात्रीभूतं भवतीति नूतन पठनं। बियर् पानीये मिथैल् आल्कोहोल् इति मारक रासवस्तोः अंशम् अस्ति। अस्य परिमाणम् अतिक्रामति चेत् कामिलारोगे नैष्यतीति पठनं च भिषग्वराः प्रस्तुवन्ति। धन्यवादः।